गणेशाय नमः। अथ पाप प्रशमन विष्णु स्तोत्रम्। पुलस्त्य उवाच। नमस्तेऽस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेऽस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यां वृषाकपे। श्रीनिवास नमस्तेऽस्तु नमस्ते भूतभावना। विश्वक्षेण नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेऽस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेऽस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तमा। नमो जयन्त विजया जयानन्तापराजिता। कृतावर्त महावर्त महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्ता नमस्ते पद्मजाप्रिया। पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभाञ्जय नमस्तेऽस्तु नमस्तेऽस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूलमहामूला मूलावास नमोऽस्तु ते। धर्मावास जलावासा श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियूधरा। वनमालाधर हरि नमस्ते धरणीधरा। अर्चिषेण महासेना नमस्ते पुरुष्टुता। बहुकल्प महाकल्पा नमस्ते कल्पनामुखा। सर्वात्मन् स्वर्ग विभु विरञ्चे श्वेतकेशवा। नीलरक्त महानीला अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् समात्मन् परमात्मका। व्योमात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेशा महाकेशा गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेशा सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूला महासूक्ष्मशुभङ्करा। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेऽस्तु पद्मेशय जलेशया। गोविन्दप्रीतिकर्ता च हंसपीताम्बरप्रिया। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दना। वामनाय नमस्तेऽस्तु नमस्ते मधुसूदना। सहर्षशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षणा। नमश्चार्थवशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसम्भव। विश्वरूप नमस्तेऽस्तु तत्तो विश्वं भूदिदं। न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः। स्कन्दपत्राङ्गकुरलता प्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मान् स्कन्धस्ते क्षत्रिया प्रभो वैश्या शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। नमस्तेऽस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेऽस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यां वृषाकपे। श्रीनिवास नमस्तेऽस्तु नमस्ते भूतभावना। विश्वक्षेण नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेऽस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेऽस्तु नमस्ते गरुडध्वजा। वरेण्य विष्णो वैकुण्ठा नमस्ते पुरुषोत्तमा। नमो जयन्त विजया जयानन्ता पराजिता। कृतावर्त महावर्ता महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्ता नमस्ते पद्मजा प्रिया। पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभाञ्जय नमस्तेऽस्तु नमस्तेऽस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूलमहामूला मूलावास नमोऽस्तु ते। धर्मावास जलावासा श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियोधरा। वनमालाधर हरि नमस्ते धरणीधरा। अर्चिषेण महासेना नमस्ते पुरुष्टुता। बहुकल्प महाकल्पा नमस्ते कल्पनामुखा। सर्वात्मन् स्वर्ग विभु विरञ्चे श्वेतकेशवा। नीलरक्त महानीला अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् समात्मन् परमात्मका। व्योमात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेशा महाकेशा गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेशा सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूला महासूक्ष्मशुभङ्करा। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेऽस्तु पद्मेशय जलेशया। गोविन्द प्रीतिकर्ता च हंसपीताम्बरप्रिया। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दना। वामनाय नमस्तेऽस्तु नमस्ते मधुसूदना। सहर्षशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षणा। नमश्चार्थवशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभवा। विश्वरूप नमस्तेऽस्तु तत्तो विश्वं भूदिदाम्। न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः। स्कन्दपत्राङ्गकुरलता प्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मान् स्कन्धस्ते क्षत्रिया प्रभो। वैश्या शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। नमस्तेऽस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेऽस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यां वृषाकपे। श्रीनिवास नमस्तेऽस्तु नमस्ते भूतभावना। विश्वक्षेण नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेऽस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेऽस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तमा। नमो जयन्त विजया जयानन्ता पराजिता। कृतावर्त महावर्ता महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्ता नमस्ते पद्मजा प्रिया। पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभाञ्जय नमस्तेऽस्तु नमस्तेऽस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूलमहामूला मूलावास नमोऽस्तु ते। धर्मावास जलावासा श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियुधरा। वनमालाधर हरि नमस्ते धरणीधरा। अर्चिषेण महासेना नमस्ते पुरुष्टुता। बहुकल्प महाकल्पा नमस्ते कल्पनामुखा। सर्वात्मन् स्वर्गविभु विरञ्चे श्वेतकेशवा। नीलरक्त महानीला अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् समात्मन् परमात्मका। व्योमात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेशा महाकेशा गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेशा सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूला महासूक्ष्मशुभङ्करा। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेऽस्तु पद्मेशय जलेशया। गोविन्द प्रीतिकर्ता च हंसपीताम्बरप्रिया। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दना। वामनाय नमस्तेऽस्तु नमस्ते मधुसूदना। सहर्षशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षणा। नमश्चार्थवशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभवा। विश्वरूप नमस्तेस्तु तत्तो विश्वं भूदिदां न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः स्कन्दपत्राङ्कुरलता प्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मान् स्कन्धस्ते क्षत्रिया प्रभो वैश्या शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। नमस्तेस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यां वृषाकपे। श्रीनिवास नमस्तेस्तु नमस्ते भूतभावना। विश्वक्षेण नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तमा। नमो जयन्त विजया जयानन्ता पराजिता। कृतावर्त महावर्त महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्ता नमस्ते पद्मजा प्रिया। पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभाञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूलमहामूला मूलावास नमोऽस्तु ते। धर्मावास जलावासा श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियुधरा। वनमालाधर हरि नमस्ते धरणीधरा। अर्चिषेण महासेना नमस्ते पुरुष्टुता। बहुकल्प महाकल्पा नमस्ते कल्पनामुखा। सर्वात्मन् स्वर्ग विभु विरञ्चे श्वेतकेशवा। नीलरक्त महानीला अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् समात्मन् परमात्मका। व्योमात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेशा महाकेशा गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेशा सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूला महासूक्ष्मशुभङ्करा। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेस्तु पद्मेशय जलेशया। गोविन्द प्रीतिकर्ता च हंसपीताम्बरप्रिया। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दना। वामनाय नमस्तेस्तु नमस्ते मधुसूदना। सहस्रशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षणा। नमश्चार्थवशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभव विश्वरूप नमस्तेस्तु तत्तो विश्वं भूदिदां न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः स्कन्दपत्राङ्गकुरलता प्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मान् स्कन्धस्ते क्षत्रिया प्रभो वैश्या शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। नमस्तेस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यां वृषाकपे। श्रीनिवास नमस्तेस्तु नमस्ते भूतभावना। विश्वक्षेण नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेस्तु नमस्ते गरुडध्वजा। वरेण्य विष्णु वैकुण्ठ नमस्ते पुरुषोत्तमा। नमो जयन्त विजया जयानन्ता पराजिता। कृतावर्त महावर्ता महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्ता नमस्ते पद्मजा प्रिया। पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभाञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूलमहामूला मूलावास नमोऽस्तु ते। धर्मावास जलावासा श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियोधरा। वनमालाधर हरि नमस्ते धरणीधरा। अर्चिषेण महासेना नमस्ते पुरुष्टुता। बहुकल्प महाकल्पा नमस्ते कल्पनामुखा। सर्वात्मन् स्वर्ग विभु विरञ्चे श्वेतकेशवा। नीलरक्त महानीला अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् समात्मन् परमात्मका। व्योमात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेशा महाकेशा गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेशा सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूला महासूक्ष्मशुभङ्करा। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेस्तु पद्मेशय जलेशया। गोविन्द प्रीतिकर्ता च हंसपीताम्बरप्रिया। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दना। वामनाय नमस्तेस्तु नमस्ते मधुसूदना। सहर्षशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षणा। नमश्चार्थवशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभव विश्वरूप नमस्तेस्तु तत्तो विश्वं भूदिदं न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः स्कन्दपत्राङ्गकुरलता प्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मान् स्कन्धस्ते क्षत्रिया प्रभो वैश्या शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। नमस्तेस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यां वृषाकपे। श्रीनिवास नमस्तेस्तु नमस्ते भूतभावना। विश्वक्षेण नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज। वरेण्य विष्णु वैकुण्ठ नमस्ते पुरुषोत्तमा। नमो जयन्त विजया जयानन्ता पराजिता। कृतावर्त महावर्त महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्ता नमस्ते पद्मजा प्रिया। पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभाञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूल महामूला मूलावास नमोऽस्तु ते। धर्मावास जलावासा श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियुधरा। वनमालाधर हरि नमस्ते धरणीधरा। अर्चिषेण महासेना नमस्ते पुरुष्टुता। बहुकल्प महाकल्प नमस्ते कल्पनामुखा। सर्वात्मन् स्वर्ग विभु विरञ्चे श्वेतकेशवा। नीलरक्त महानीला अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् समात्मन् परमात्मका। व्योमात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेशा महाकेशा गुडाकेश नमोऽस्तु ते। मुञ्जकेश हर्षिकेशा सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूला महासूक्ष्मशुभङ्करा। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेस्तु पद्मेशय जलेशया। गोविन्द प्रीतिकर्ता च हंसपीताम्बरप्रिया। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दना। वामनाय नमस्तेस्तु नमस्ते मधुसूदना। सहर्षशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षणा। नमश्चार्थवशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभव। विश्वरूप नमस्तेस्तु तत्तो विश्वं भूदिदं। न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः। स्कन्दपत्राङ्गकुरलता प्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मान् स्कन्धस्ते क्षत्रिया प्रभो। वैश्या शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। नमस्तेस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यां वृषाकपे। श्रीनिवास नमस्तेस्तु नमस्ते भूतभावना। विश्वक्षेण नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज। वरेण्य विष्णु वैकुण्ठ नमस्ते पुरुषोत्तमा। नमो जयन्त विजया जयानन्ता पराजिता। कृतावर्त महावर्त महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्ता नमस्ते पद्मजा प्रिया। पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभाञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूलमहामूला मूलावास नमोऽस्तु ते। धर्मावास जलावासा श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियोधरा। वनमालाधर हरि नमस्ते धरणीधरा। अर्चिषेण महासेना नमस्ते पुरुष्टुता। बहुकल्प महाकल्पा नमस्ते कल्पनामुखा। सर्वात्मन् स्वर्गविभु विरञ्चे श्वेतकेशवा। नीलरक्तमहानीला अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् समात्मन् परमात्मका। व्योमात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेशा महाकेशा गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेशा सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूला महासूक्ष्मशुभङ्करा। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेस्तु पद्मेशय जलेशया। गोविन्दप्रीतिकर्ता च हंसपीताम्बरप्रिया। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दना। वामनाय नमस्तेस्तु नमस्ते मधुसूदना। सहस्रशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षणा। नमश्चार्थवशिरसि महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभव विश्वरूप नमस्तेस्तु तत्तो विश्वं भूदिदं न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः स्कन्दपत्राङ्गकुरलता प्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मान् स्कन्धस्ते क्षत्रिया प्रभो वैश्या शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। नमस्तेस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यां वृषाकपे श्रीनिवास नमस्तेस्तु नमस्ते भूतभावना विश्वक्षेण नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तमा। नमो जयन्त विजया जयानन्ता पराजिता कृतावर्त महावर्ता महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्ता नमस्ते पद्मजा प्रिया पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभाञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूलमहामूला मूलावास नमोऽस्तु ते। धर्मावास जलावासा श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियुधरा वनमालाधर हरि नमस्ते धरणीधरा। अर्चिषेण महासेना नमस्ते पुरुष्टुता बहुकल्प महाकल्पा नमस्ते कल्पनामुखा। सर्वात्मन् स्वर्गविभु विरञ्चे श्वेतकेशवा नीलरक्तमहानीला अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् समात्मन् परमात्मका व्योमात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेशा महाकेशा गुडाकेश नमोऽस्तु ते। मुञ्जकेश हर्षिकेशा सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूलमहास्थूला महासूक्ष्मशुभङ्करा श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेस्तु पद्मेशय जलेशया गोविन्दप्रीतिकर्ता च हंसपीताम्बरप्रिया। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दना वामनाय नमस्तेस्तु नमस्ते मधुसूदना। सहर्षशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षणा। नमश्चार्थवशिरसि महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभव। विश्वरूप नमस्तेस्तु तत्तो विश्वं भूदिदं। न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः। स्कन्दपत्राङ्गकुरलता प्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मान् स्कन्धस्ते क्षत्रिया प्रभो। वैश्या शाखादलं शूद्रा वनस्पते नमोऽस्तु ते।